नमो नमः संस्कृत मित्राणी। आज हम लेके आए हैं संस्कृत के महान कवि भारवी जी कृत किरातार्जुनीयं प्रथम सर्ग। श्रियः करुणामधिपस्य पालिनीं प्रजासु वृत्तिं यं युङ्क्तवेदितुं सवर्णिलिङ्गे विदितः समाययो युधिष्ठिरनद्वैतवने वनेचरः। कृतप्रणामस्य महीभुजे जितां सपत्नेन निवेदयिष्यतः न विव्यथे तस्य मनो न हि प्रियं प्रवक्तुमिच्छन्ति मृषाहितैषिणः। द्विषां विघाताय विधातुमिच्छतो रहसि अनुज्ञामधिगम्य भूभृतः ससौष्ठवादार्य विशेषशालिनीं विनिश्चितार्थमिति वाचम् आददे। क्रियासु युक्तैर्नपचारचक्षुषो न वञ्चनीयाः प्रभवो अनुजीवभिः अतो हर्षिक्षन्तुमसाधु साधु वा हितं मनोहारि च दुर्लभं वचः। सखिं सखा साधून् शासति योऽधिपं हितान्यः संशृणुते सखिं प्रभु सदानुकूलेषु हि कुर्वते रतिं नृपेषु अमातेषु च सर्वसम्पदः। निसर्गदुर्बोधम् अबोधविक्लवाः कव भूपतीनां चरितं कव जन्तवः तव अनुभावो अयं वेदीयन्मया निगूढतत्त्वं नैवर्त्वं विदिशाम्। विशङ्कमानुभवतः पराभवं न पासनोऽस्तोऽपि वनधिवासिनः दुरोदरच्छदं जितां समीहते नयेन जेतुं जगतीं सुयोधनः। तथापि जिहिमस भवज्जिगीषया तनोति शुभ्रं गुणसम्पदा यशः समुन्नयन भूतिमनार्य सङ्गमाद् वरं विरोधोऽपि समं महात्मभिः। कृतारिषड्वर्गजयेन मानवीम् अगम्यरूपां पदवीं प्रपित्सुना विभज्य नक्तं दिवम् अस्ततन्द्रिणा वितन्यते तेन नयेन पौरुषम्। सखीनिव प्रीतियुजोऽनुजीविनः समानमानानो सुहृदश्च बन्धुभिः ससन्ततं दर्शयते गतसमयः कृताधिपत्यामिव साधुबन्धुताम्। आसक्तमाराधयतो यथा यथं विभज्य भक्त्या समपक्षपातया गुणानुरागादिव सख्यमीयम न बाधते अस्य त्रिगणः परस्परम्। निरत्ययं सामनदानवर्जितं न भूरिदानं विरहय सत्क्रियां प्रवर्तते तस्य विशेषशालिनी गुणानुरोधेन विना न सत्क्रिया। वसूनि वाञ्छन्वशी न मन्युना स्वधर्म इत्येव निवृत्तिकारणः गुरुपदिष्टेन रिपौ सुते अपि वा निहन्ति दण्डेन सधर्मविप्लवम्। विधाय रक्षान् परितः परितरान् अशङ्किताकारमुपैति शङ्कितः क्रिया अपवर्गेषु अनुजीवि साधुकृताः कृतज्ञतामस्य वदन्ति सम्पदः। अनारतं तेन पदेषु लम्भिता विभज्य सम्यग् विनियोगसत्क्रियाः फलन्ति उपायाः परिबृंहितायति उपेत्य सङ्घर्षमिवार्थसम्पदः। एकराजन्यरथाश्वसङ्कुलं तदीयमास्थाननिकेतन अजिरं नयत्ययुगमच्छद्गन्धिरार्द्रतां भृशं नृपोऽयपायन्दन्तीनां मदः। सुखेन लभ्या दधतः कृषीवलै अकृष्ट्यपच्या इव सस्यसम्पदः वितन्वती क्षेमम् अदेव मातृकाश्चिराय तस्मिन् कुर्वश्च का सती।
उदारकीर्ते उदयं दयावतः प्रशान्तबाधं दिशतोऽभिरक्षया स्वयं प्रदुग्धे अस्य गुणै उपस्नुता वसूपमानस्य वसूनिमेदिनी महोजसो मानधनार्चिता धनुर्व्रता संयति लब्धकीर्तया न सन्तास्तस्य न भिन्नवृत्तयः प्रियाणि वाञ्छत्यस्भिः समीहितुम् महीव्रतां सच्चरितैश्चरैक्रियाः सवेदनिःशेषं शेषितक्रियः महोदयस्तस्य हितानुबन्धभिः प्रतीयते धातुरिवेहितं फलैः न तेन सज्जं क्वचिद् उद्यतं धनुः कृतन्न वा कोपविजयम् आननं गुण अनुरागेण शिरोभिरुह्यते नराधिपैर्यमाल्यमिवास्य शासनम् स यौवराज्यनवयौवनोद्धतं निधाय दुःशासनमिद्धशासन मखेषु अखिन्नो अनुमतः पुरोधस धिनोति हव्येन हिरण्यरेतसम् प्रलीनभूपालमपि स्थिरायति प्रशासदावारधिमण्डलं भुवः सचिन्त्यत्येवोभयस्त्वदेष्यति अहो दुरन्ता बलवद्विरोधिता कथाप्रसङ्गेन जने उदाहृतात् अनुस्मृता खण्डलसुनो विक्रम तव अभिधानात् व्यथते न तानन सदुत्साहान मन्त्रपदादिवोर्गः तदाशु कर्तुं त्वयि जिम् उद्यते विधीयतां तत्र विधेयमुत्तरं परप्रणीतानि वचांसि चिन्वता प्रवत्यसाराः खलु मादृशां गिरः इतीरयित्वा गिरमात सत्क्रिये गते यथ पत्यो वनसन्निवासिनां प्रविश्य कृष्णा सदनं महीभुज तदा चचक्षे अनुजसन्निधौ वचः निशम्य सिद्धिमिदिशितामुपाकृति ततस्ततस्तया विनियन्तुमक्षमा नृपस्य मन्यव्यवसाय दीपने उदाजहार द्रुपदात्मजा गिरः भवादृशेषु प्रमदा जनोदितं भवत्यधिक्षेप इव अनुशासनं तथापि वक्तुं व्यवसाययन्ति मां निरस्तनारीसमयादुराधयः अखण्डमाखण्डलतुल्यधामभिश्चिरं धृता भूपतिः स्ववंशजे त्वया आत्महस्तेन महीमदृच्यता मतङ्गजेनिस्त्रगि इव अपवर्जिता रजन्ति ते मूढधियः पराभवं भवन्ति मायाविषूयेन मायिनः प्रविश्य हि घनन्ति शठास्तथा विधान् असंव्रताङ्गानि निशिताय वेशवः गुणानुरक्तामनुरक्तसाधनः कुलविमानि कुलजामुनराधिपः परस्तुदन्यः क इव अपहारयेत् मनोरमामात्मवधूमिव श्रियम् भवन्तमेतर्हि मनस्वी गर्हिते विवर्तमानमनरदेव वर्तमनि कथन्न मन्युज्ज्वलत्योदीरतः शमेतरुं शुष्कमिवाग्निरुच्छिकः अवन्द्यकोपस्य विहन्तुरापदां भवन्ति वश्यः स्वमेव देहिनः अमर्षशून्येन जनस्य जन्तुना न जातहारदेन न विदुषादरः परिभ्रमल्लोहितचन्दनोचितः पदातिरन्तरिगिरिरेणुरुषितः महारथः सत्यधनस्य मानसं दुनोति न कच्चेदयं प्रकोदरः विजित्य यः प्राज्यमयच्छद् उत्तरान् कुरून् कुप्यं वसुवासवोपमः सवल्कलवासांसि तव अधुना हरन् करोति मन्यं न कथं धनञ्जयः वनान्तशय्याकठिनीकृताकृति कचाचितौ विषिवग इवागजौ गजौ कथं त्वमेतौ धृति संयमो यमो विलोक्यन्योत्सहसेन बाधितुम् इमामहं वेदनताभकी धियं विचित्ररूपाः खलु चित्तवृत्तयः विचिन्तयन्त्या भवदात् पदं परां रुजन्ति चेतः प्रसभं ममाधयः पुराधिरूढः शयनं महाधनं विबोध्यसे यः स्तुतिगीतिमङ्गलैः
अद्भद्रभामधिशय्य स स्थलीं जहासि निद्रामाश्य वै शिवारुतैः पुरोपनीतं नृपरामणीयकं द्विजातिशेषेण यदेतदन्धसा तदत्यतेव निफलाशिनः परं परैति कार्श्यं यशसा समं वपुः नारतं यौमणिपीठशायिनो अरञ्ज्यद्राजशिरःस्त्रजामरज निषीदतस्तौ चरणौ वनेषु ते मृगदविजालोनशिखेषु बर्हिषाम् द्विष्यन्निमित्ता यदीयं दशा ततः समूलमुन्मूलयतीव मे मनः परैर्पर्यासितवीर्यसम्पदां पराभवापि उत्सव एव मानिनाम् विहाय शान्तिं नृपधाम तत्पुनः प्रसीद सन्धेहि वधाय विद्विषां व्रजन्ति शत्रून् वधूय निःस्पृहा शमेन सिद्धिं मुनयो न भूभृतः पुरः सराधामवतां यशोधनः सुदुःसहं प्राप्य निकारमीदृशं भवादृशाश्चेदधिकुर्वते रतिं निराश्रया हन्तहता मनस्विता अथ क्षमामेव निरस्तविक्रमश्चिराय पर्येषि सुखस्य साधनं विहाय लक्ष्मीपतिलक्ष्मकारमुकं जटाधरः सुञ्जुहुधीः पावकम् पुष्पिताग्रच्छन्द न समयपरिरक्षणं क्षमं ते निकृतिपरेषु परेषु भूरिधाम्नः अरिषो हि विजयार्थिनः क्षितिशा विद्धति सोपधि सन्धिदूषणानि मालिनी छन्द विधिसमयनियोगात् दीप्तिसंहारजिहिमं शिथिलवसुम् अगाधे मग्नमापद्य पयोधौ रिपुतिमरम् उदस्य उदीयमानं दिनादौ दिनकृतमिव लक्ष्मी त्वामसमभ्येतु भूयः धन्यवाद।